गाय सिस्रये वृद्धस्य वहद्भिः अस्य प्राणादवानन्त्यन्तस्तरदीयकरोचनः रक्ष्यन्मकिषस्तुवः यस्त्वः कृतो परोपमन्यनाय सर्वत्या सुकल्पमग्रे तत्तव पुनोद्वीपयामसि यद्मन्यपराप्तस्य पृथिवीमनुदध्वसेः आदित्या विश्वे तद्देव वसवस्य समाभरन्ने मेदिनी देवी वसुन्धरा स्यावसुधा देवी वासवीः ब्रह्मवर्चस पृतनाकं स्वात्रं षट्कुर्मणः देवी हिरण्यगर्भिणी देवी प्रसोदरीः रसने सत्यायने सीता समुद्रवती सावित्री हनो देवी मह्यगीः महोदरिणी महोद्यदुष्टा शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी व्यापिनी सरसरिदिगा वायुपरि जलसेनी सुयन्धाराया सत्सन्दो परिमेदिनी सोपरिदत्तङ्गाय विष्णुपत्नी महीं देवीं माधवीं माधवप्रियां लक्ष्मीं प्रैसकीं देवीं नमामच्युतवल्लभाम्। ॐ धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात्। ॐ धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात्। स्माने विन्देयं पुरुषानहं महादैन्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। जातवेदसे सुनवामसो मम राति यतो निदः दिवेदः परिषदति दुर्गाणि विश्वानामे मदिन्दुन्दुरिताभ्यग्निः तामग्निवर्णान्तमदाज्वलन्तीं वैरोचनीं कर्मफले दुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये। सुतरसि तरसे नमः। अग्ने त्वं पारयानं यो अस्मान् स्वस्तिभिरिति दुर्गाणि विश्वा भूश्च पृथ्वी बहुलानभुर्वी भवतो गायतनयाय संयोः विश्वानि नो दुर्गः जातवेदस्य दुरितादिवर्षि अग्ने अत्रिमन्मनसास्माकं बोध्यविदा तनूनां सहमानमुग्रम।